श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्रीस्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय श्रीस्वामी समर्थाय नमः मी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्रीस्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय श्रीस्वामी समर्थाय नमः मी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्रीस्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय श्रीस्वामी समर्थाय नमः आमी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय श्रीस्वामी समर्थाय नमः समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वनोकामना सिद्धेय दानी श्री स्वामी नमः ओम श्री स्वामी समर्था नम ओं पर्रह्मस्वू अनंत अनशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय श्रीस्वामी समर्थाय नमः मी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्रीस्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय श्रीस्वामी समर्थाय नमः समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्व मना सिद्धेय अखंडे श्री स्वामी समर्थाय नमः ओम श्री स्वामी समर्थाय नमः स्वरूपाय त्रैलोक्य विजयाय अनंत शक्ति धारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामीसमर्थाय नमः स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानी श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्रीस्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय श्री श्रीस्वामी समर्थाय नमः ॐ श्रीस्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणा सिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्रीस्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणा सिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय श्री श्रीस्वामी समर्थाय नमः ॐ श्रीस्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानी श्रीस्वामी समर्थाय नमः ॐ श्रीस्वामी समर्थाय नमः परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे सिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानी श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानी श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणा सिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददाे श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे विनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानी श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणा सिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणा सिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानी श्रीस्वामी समर्थाय नमः ॐ श्री समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानी श्रीस्वामी समर्थाय नमः ॐ श्री स्वामी समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनानाथाय करुणासिन्धवे भक्तवत्सलाय सर्वरोगनिवारणाय सर्वदुःखहरणाय सर्वमनोकामनासिद्धेय अखण्डानन्ददानीये श्रीस्वामी समर्थाय नमः ॐ श्री समर्थाय नमः ॐ परब्रह्मस्वरूपाय त्रैलोक्यविजयाय अनन्तशक्तिधारिणे दीनाथाय करुणासिन्धवे भक्तवत्सलाय